दशकम् 60 गोपीवस्त्रापहरणं कल्यतां रागं। मदनातुरचेतसोऽन्वहं मदनातुरचेतसोऽन्वहं भवदङ्घ्रिद्वयदास्य काम्यया भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीम्नि सैकतीं यमुनातटसीम्नि सैकतीं तरलाक्ष्यो गिरिजां समर्चिचन् तरलाक्ष्यो गिरिजां समर्चिचन् मदनातुरचेतसोऽन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीम्नि सैकतीं तरलाक्ष्यो गिरिजां समर्चिचन्। तव नाम कथारथाः समं तव नाम कथारथाः समं सुदृशप्रातरुपागता नदीं सुदृशप्रातरुपागता नदीम् उपहारशतैरपूजयन् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति दयितो नन्दसुतो भवेदिति। तव नाम कथारथाः समं सुदृशप्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति। इति मासमुपाहितव्रताः इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलो नदीतटं करुणामृदुलो नदीतटं समयासीत्तदनुग्रहेच्छया समयासीत्तदनुग्रहेच्छया। इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्ष्यता भवान् करुणामृदुलो नदीतटं समयासीत्तदनुग्रहेच्छया। नियमावसितौ निजाम्बरं नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा तटसीमन्यवमुच्यतास्तदा यमुनाजलकेलनाकुलाः यमुनाजलकेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः पुरतस्त्वामवलोक्य लज्जिताः। नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुनाजलकेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः। त्रपया नमिताननास्वतो त्रपया नमिताननास्वतो वनिता स्वम्बरजालमन्तिके वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहो निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान् विटपं त्वं तरसाधिरूढवान्। त्रपया नमिताननास्वतो वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान्। इह तावदुपेत्य नीयताम् इह तावदुपेत्य नीयतां वसनं वः सुदृशो यथा यथं वसनं वः सुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि इति नर्म मृदुस्मिते स्मयि ब्रुवति व्यामुमुहे वधूजनैः ब्रुवति व्यामुमुहे वधूजनैः। इह तावदुपेत्य नीयतां वसनं वः सुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि ब्रुवति व्यामुमुहे वधूजनैः। अयि जीव चिरं किशोर अयि जीव चिरं किशोर नस्तव दासीरवशीकरोषि किं नस्तव दासीरवशीकरोषि किं प्रदिशाम्बरमम्बुजेक्षणेति प्रदिशाम्बरमम्बुजेक्षणेति। उदितस्त्वं स्मितमेव दत्तवान्। उदितस्त्वं स्मितमेव दत्तवान्। अयि जीव चिरं किशोर नस्तव दासीरवशीकरोषि किं प्रतिशाम्बरमम्बुजेक्षणेति उदितस्त्वं स्मितमेव दत्तवान्। अधिरुह्य तटं कृताञ्जलिः। अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्ष्यताः। परिशुद्धा स्वगतिर्निरीक्ष्यताः। वसनानखिलान्यनुग्रहं वसनानखिलान्यनुग्रहं पुनरेवं गिरमप्यदा मुदा। पुनरेवं गिरमप्यदा मुदा। अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्ष्यताः। वसनानखिलान्यनुग्रहं पुनरेवं गिरमप्यदा मुदा। विदितं ननु वो मनीषितं। विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं। वदितारस्त्विह योग्यमुत्तरं। यमुनापुलिने सचन्द्रिकाः। यमुनापुलिने सचन्द्रिकाः क्षणदायित्यबलास्त्वमूचिवान्। क्षणदायित्यबलास्त्वमूचिवान्। विदितं ननु वो मनीषितं वदितारस्त्विह योग्यमुत्तरं। यमुनापुलिने सचन्द्रिकाः क्षणदायित्यबलास्त्वमूचिवान्। उपकर्ण्य भवन्मुखच्युतं। उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्ति वचो मृगीदृशः। मधुनिष्यन्ति वचो मृगीदृशो। प्रणयादै वीक्ष्य वीक्ष्यते। प्रणयादै वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः। वदनाब्जं शनकैर्गृहं गताः। उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्ति वचो मृगीदृशो। प्रणयादै वीक्ष्य वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः। इति नन्वनुगृह्य वल्लवीः। इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन्। विपिनान्तेषु पुरेव सञ्चरन्। करुणाशिशिरो हरे हर। करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिं। त्वरया मे सकलामयावलिम्। इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन्। करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिम्। श्रीहरये नमः।